श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 33 सर्गः। ततः शूर्पणखादीना रावणं लोकरावणम् अमात्यमध्ये संक्रुद्धा परुषं वाक्यमब्रवीत्। प्रमत्तः कामभोगेषु स्वैरवृत्तो निरङ्कुशः समुत्पन्नं भयं घोरं बोद्धव्यं नावबुध्यसे। सक्तं ग्राम्येषु भोगेषु कामवृत्तं महीपतिं लुब्धं न बहुमन्यन्ते श्मशानाग्निमिव प्रजाः। स्वयं कार्याणि यः काले नानुतिष्ठति पार्थिवः स तु वै सह राज्येन तैश्च कार्यैर्विनश्यति। अयुक्तचारं दुर्दर्शम् अस्वाधीनं नराधिपं वर्जयन्ति नरा दूरात् नदीपङ्कमिव द्विपाः। ये न रक्षन्ति विषयम् अस्वाधीना नराधिपाः तेन वृद्ध्या प्रकाशन्ते गिरयः सागरे यथा। आत्मवद्भिः विगृह्यत्वं देवगन्धर्वदानवैः अयुक्तचारश्च फलः कथं राजा भविष्यसि। त्वं तु बालस्वभावश्च बुद्धिहीनश्च राक्षसा ज्ञातव्यं तु न जानीषे कथं राजा भविष्यसि। येषां चारश्च कोशश्च नयश्च जयतां वरा अस्वाधीना नरेन्द्राणां प्राकृतैस्ते जनैः समाः। यस्मात् पश्यन्ति दूरस्थान् सर्वान् अर्थान् नराधिपाः चारेण तस्मादुच्यन्ते राजानो दीर्घचक्षुषः। अयुक्तचारं मन्ये त्वां प्राकृतैः सचिवैर्वृतं स्वजनं तु जनस्थानं हतं यो नावबुध्यसे। 14 रक्षसां क्रूरकर्मणां हतान्येकेन रामेण खरश्च सह दूषणः। ऋषीणामभयं दत्तं कृतक्षेमाश्च दण्डकाः धर्षितं च जनस्थानं रामेणाक्लिष्टकर्मणा। त्वं तु लुब्धः प्रमत्तश्च पराधीनश्च रावण विषये स्वे समुत्पन्नं भयं यो नावबुध्यसे। तीक्ष्णमल्पप्रदातारं प्रमत्तं गर्वितं शठं व्यसने सर्वभूतानि नाभिधावन्ति पार्थिवम्। अतिमानिनमग्राह्यम् आत्मसम्भावितं नरं क्रोधिनं व्यसने हन्ति स्वजनोऽपि महीपतिम्। नानुतिष्ठति कार्याणि भयेषु न बिभेति च क्षिप्रं राज्याच्युतो दीनः तृणैस्तुल्यो भविष्यति।
शुष्कैः काष्ठैर्भवेत् कार्यम् लोष्टैरपि च पांशुभिः न तु स्थानात् परिभ्रष्टैः कार्यं स्याद्वसुधाधिपैः उपभुक्तं यथा वासः स्रजो वा मृदिता यथा एवं राज्यात् परिभ्रष्टः समर्थोऽपि निरर्थकः अप्रमत्तश्च यो राजा सर्वज्ञो विजितेन्द्रियः कृतज्ञो धर्मशीलश्च स राजा तिष्ठते चिरम् नयनाभ्यां प्रसुप्तोऽपि जागर्ति नयचक्षुषा व्यक्तक्रोधप्रसादश्च स राजा पूज्यते जनैः त्वं तु रावणदुर्बुद्धिः गुणैरेतैः विवर्जितः यस्य ते अविदितश्चारैः रक्षसां सुमहान् वधः परावमन्ता विषयेषु सङ्गतः न देशकालप्रविभागतत्त्ववित् अयुक्तबुद्धिर्गुणदोषनिश्चये विपन्नराज्यो न चिराद्विपत्स्यसे इति स्वदोषान् परिकीर्तितांस्तया समीक्ष्य बुद्ध्या क्षणदाचरेश्वरः धनेन दर्पेण बलेन चान्वितः विचिन्तयामास चिरं स रावणः इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये अरण्यकाण्डे 33 सर्गः।